अथ दामोदरस्तोत्रम् मत्स्याकृतिधर जय देवेश वेद विबोधक कूर्मस्वरूप मन्दर गिरिधर सूकर भूमि विधारक जय देवेश काञ्चन लोचन नरहरिरूप दुष्टहिरण्यकभञ्जन जय भो जय जय वामन बलिविध्वंसिन् दुष्टकुलान्तक भार्गवरूप जय विश्रवसुत विध्वंसिन् जय कंसारेयतु कुलतिलका। जय वृन्दावन चर देवेश देवकीनन्दन नन्द कुमार जय गोवर्धनधरवत्सारे धेनुकभञ्जन जय कंसारे रुक्मिणिनायक जय गोविन्द सत्यावल्लभपाण्डवबन्धो खगवरवाहन जय पीठारे जय मुरभञ्जन पाथसखे त्वम् भौमविनाशक दुर्जन हारिन् सज्जन पालक जय देवेश शुभगुणपूरित जय विश्वेश जय पुरुषोत्तम नित्य विबोधा भूमिभरान्तककारणरूप का जयखरभञ्जन देववरेण्या विधि भवमुखसुरसत सुवन्दित सच्चरणाम्बुजकञ्ज सुनेत्र सकलसुरासुरनिग्रहकारिन् पूतनि मारण जय, देव जय देवेश यद्भ्रूविभ्रममात्रात्तदिदम् आकमलासनशम्भुविपाद्यम् सृष्टिस्थितिलय मृच्छति सर्वं स्थिरचरवल्लभस त्वं जय भो जय यमलार्जुनभञ्जनमूर्ते जय गोपीकुचकुङ्कुमाङ्किताङ्ग पाञ्चाली परिपालन जय भो जय गोपीजनरञ्जन जय भो जय रासोत्सवरतलक्ष्मीश सततसुखार्णव जय कञ्जाक्ष जय सुरेश बालक्रीडन भो त्वं मुनिवरवन्दितपदपद्मेश कालीयफणि जय भो द्विजपत्न्यर्पितमत्सि विभोन्नम् क्षीराम्बुधि देव वरद महाबल जय जय कान्ता दुर्जन मोहक बुद्धस्वरूप सज्जन बोधक विध्वंसिन् जय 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 भो जय विश्वात्मन् इति मन्त्रं पठन्नेव कुर्यान्नीराजनं बुधः घटिकाद्वयशिष्टायां स्नानं कुर्याद्यथाविधि इति दामोदरस्तोत्रम् मत्स्यकरूपलयोदविहारिन् वेदविनेत्र चतुर्मुखवन्द्य कूर्मस्वरूपकमन्दरधारिन् सुकररूपक दानवशत्रो भूमिविधारकयज्ञवराङ्ग देवानृसिंह हिरण्यकशत्रो सर्वभयान्तकदैवतबन्धो वामन वामनमाणववेश दैत्यवरान्तककारणरूप राम भृगुद्वसूर्जितदीत्ते क्षत्रकोलान्तकशम्भुवरेण्य राघव राघव राक्षसशत्रो मारुतिवल्लभ जानकी कान्त सुन्दर रूप रुक्मिणी वल्लभ पाण्डवबन्धो नन्दन नंदा कुमार वृन्दावनाञ्चन गोकुलचन्द्र